We'll do Durga Suktam and then we'll integrate the Sri Suktam with this Mula Mantra, and then we will have a final Purnahuti and Namaskaram process. Please witness the complete puja. Last week we have seen Gajalakshmi coming in Agni. Sai Praveen, one of our devotee and sponsor, has sent a screenshot. We have seen it. Today we are going to see Sandhana Lakshmi in Agni. So I will allow a priest to say some words about Sandhana Lakshmi. Agama Parvati Pataye Agama Mahadeva. இன்றைய தினம் சந்தான லட்சுமி ஹோமம். Today is Sandhana Lakshmi. Santhana Lakshmi அப்படின்னு சொல்லும் பொழுது இதனுடைய மூலம் அப்படின்னு பார்த்தீங்கன்னாக்கா தாய். So Sandhana Lakshmi is referred to the root of that is mother. தாய் இல்லாமல் நமக்கு எந்த விதமான காரியமும் நிச்சயம் நடக்காது. சின்ன குழந்தையிலிருந்து பெரிய வயது வரையிலும் தாயினுடைய அனுகிரகம் இருந்தால்தான் நம்மளால எதுவும் செய்ய முடியும். Without mother we can't achieve anything. From the small child to the grown-up adult, the mother is a compassionate rupa for everyone. அது மட்டுமல்ல, not only that, தவறு செய்தாலும் மன்னிக்கக்கூடிய தன்மை ஒரு தாய்க்கு மட்டும்தான் உண்டு. Not only that, if you punish, if you have been doing some sins or any issues, the mother is the first person to forgive the child. அதனால தவறை திருத்தி அந்த தவறு நல்ல வழியிலே கொண்டு செல்லக்கூடிய தாயாக இருக்கக்கூடியவள் சந்தான லட்சுமி என்று சொன்னால் மிகையாகாது. Same way, Sandhana Lakshmi will, we are like childs. Sandhana Lakshmi will protect us from all our sins. She will bless us with giving us like a mother, she will protect us. ஒவ்வொரு வகையிலே ஒவ்வொருவருக்கு சந்தான லட்சுமி அருள் பாலிக்கிறார். Every way Sandhana Lakshmi is giving us boons. அதாவது குழந்தை இல்லாதவர்களுக்கு குழந்தை பாக்கியமும், for person who is not yet got the child, who is suffering from getting childbirth, தாயாக இருந்து they will get immediate child. தாயாக இருந்து அன்பு காட்டுவதற்கும், like mother, she will show you the compassionate, she will whatever ill fate you have, ill fortune, மற்ற செல்வங்களை you have, she will give, she will be very compassionate to you. She will pacify you and give you some good ways in your life. குழந்தை செல்வங்கள் மட்டுமல்லாது மற்ற அனைத்து செல்வங்களையும் நமக்கு அருள்பாலித்து காத்தருள்வார் சந்தான லட்சுமி. Not only child welfare, child health and child prosperity, she will also give you all the 16 wealths in your life. அதனால நமக்கு சந்தான லட்சுமி என்று சொல்லும் பொழுது நமக்கு என்ன தேவையோ அதனுடைய வகையிலே நாம் பிரார்த்தனை செய்து கொண்டு, so Sandhana Lakshmi, we should pray with our humble prayers should go to her feet today, so that we will get the complete boon from her. மூல மந்திரம். Today's Mula Mantra is Om Shreem Cream Kleem Om Shreem Cream Kleem Shreem Santhana Lakshmi நமஹ. Shreem Sandhana Lakshmiye நமஹ. பிறகு அதை ஸ்வாகாவாக நாம் செய்கிறோம். You can do that with namaha, but when you are doing an agni, you will use swaha. அது மட்டுமல்ல, not only that, யாதேவி சர்வபூதேஷு மாத்ரு ரூபேண சம்ஸ்திதா. யாதேவி சர்வபூதேஷு மாத்ரு ரூபேண சம்ஸ்திதா. நமஸ்தஸ்யை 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 நமோ நமஹ. நமஸ்தஸ்யை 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 நமோ நமஹ. அதாவது எனக்கு அம்மாவாக யாதேவி என்னுடைய தாயாக இருக்கக்கூடிய அஷ்ட சந்தான லட்சுமியே மாத்ரு ரூபேண, அதாவது மாத்ருனா அம்மா, அம்மான்னு பேரு. My dear mother Sandhana Lakshmi. அதனால சந்தான லட்சுமி என்பது நம்மளுடைய இந்து மதத்துல, நம்ம இந்து மதம் மட்டுமல்ல பௌத்த மதங்கள் கூட தேவகுமாரிகா அப்படின்னு சொல்லி மகாலட்சுமியை போற்றுகிறார்கள். எல்லாமே நமக்கு வந்து even in Buddhism they have a rupa of Mahalakshmi which they are worshipping. Devakumarika. So yes, Devakumarika. அந்த மாதிரி எல்லோரும் பார்த்தீங்கன்னா பழைய காலத்துல சந்திரகுப்த மௌரியர்கள்லாம் பார்த்தீங்கன்னா லட்சுமி நாணயத்தை பொறித்திருக்கிறார்கள். மகாலட்சுமி சந்திர மௌரியருடைய ஆட்சி காலத்துல லட்சுமியை நாணயத்தை பொறித்திருக்கிறார்கள். அதனால மகாலட்சுமி என்பது the coins in ancient kingdoms in India. பூர்வ காலம் தொட்டு வழிபாடுகள் இருக்கிறது என்பது அர்த்தமாகும். The Mahalakshmi rupa being embedded in the coins and it has been very auspicious for all the kings. இடையிலே ஏற்பட்ட எந்த விதமான இது கிடையாது. இது ஆரம்பத்திலிருந்து எப்படி அலைமகள் கடலிலிருந்து தோன்றி நமக்கு அருள் பாலித்தாலோ அந்த காலத்திலிருந்து அதற்கு முன்னதாகவும் அந்த அருள் நடந்து கொண்டிருக்கின்றது. So the complete blessings and boons will come to you today. Please do your prayers. அதனால இன்றைய தினம் சந்தானலட்சுமியை பிரார்த்தனை செய்து சகல சௌபாகியங்களையும் பெற வேண்டுகிறோம். So we wish you very best to get the complete blessings from Santanalakshmi. Shreem cream cream லோங்கங்கணபதியே பரமசுரஜன்ய ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ரீம் க்ளீம் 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 லோங்கங்கணபதியே பரமசுரஜன்ய ஸ்வாஹா ஸ்வாஹா. மகாகணபதயே நமः. ஓம் வக்ரதுண்ட மகாகாய சூரியகோடி சமப்பிரபா விக்னம் குரு மே தேவா சர்வகார்யேஷு சர்வதா ஸ்வாஹா. வக்ரதுண்ட மகாகாய சூரியகோடி சமப்பிரபா விக்னம் குரு மே தேவா சர்வகார்யேஷு சர்வதா ஸ்வாஹா. ஓம். ஓம் ஸ்ரீம் க்ரீம் க்ளீம் ஸ்ரீம் சந்தாலட்சுமி ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ரீம் க்ளீம் ஸ்ரீம் சந்தாலட்சுமி ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ரீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ரீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஓம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் க்ளீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் க்ளீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் க்ளீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் க்ளீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் க்ளீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா ஸ்வாஹா. ஓம் ஸ்ரீம் க்ளீம் ஸ்ரீம் சந்தான மகாலட்சுமி நம ஸ்வாஹா स्वाहा ओम श्रीं क्लीं क्लीं संतान महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं संतान महालक्ष्मी नमः स्वाहा। स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा ओम श्रीं क्लीं श्रीं सन्ता महालक्ष्मी नमः स्वाहा स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। भाग्यलक्ष्मी करतलकमले सर्वदा धान्यलक्ष्मी दोर्दण्डे वीरलक्ष्मी हृदयरन्ध्रे पूर्णकारुण्यलक्ष्मी सर्वाङ्गे सौख्यलक्ष्मी सरजनमगुणा आडम्बरे कीर्तिलक्ष्मी दिग्वाग्रे सत्यलक्ष्मी सरजनगुणा गणीलक्ष्मी। ॐ श्रीं ह्रीं क्लीं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि मे स्वाहा। ओम ऐं श्रीं क्लीं महालक्ष्मी नमः सन्तान महालक्ष्मी स्वाहा। Santana Lakshmi is appearing in Agni. Please pray to her. Santana Lakshmi is appearing in Agni. Please pray to her. सौन्दरीं सुन्दरमुखीं सत्सन्धानभिवर्धिनीं सौभाग्यराजिसम्भानां सर्वसौभाग्यवर्धिनीं। ॐ सौन्दरीं सुन्दरमुखीं सन्तानवर्धिनीं सौभाग्यराजिसम्भानां सर्वसौभाग्यवर्धिनीं स्वाहा। सौन्दरीं सुन्दरमुखीं सत्सन्तानवर्धिनीं सौभाग्यराजिसम्भानां सर्वसौभाग्यवर्धिनीं स्वाहा। सौन्दर्यं सुन्दरमुखीं सन्तानाभिवर्धनीं सौभाग्यराजसम्भाणां सर्वसौभाग्यवर्धनीं स्वाहा। सौन्दर्यं सुन्दरमुखीं सन्तानाभिवर्धनीं सौभाग्यराजसम्भाणां सर्वसौभाग्यवर्धनीं स्वाहा। सौन्दर्यं सुन्दरमुखीं सत्सन्तानाभिवर्धनीं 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 सौभाग्यराजसम्भाणां सर्वसौभाग्यवर्धनीं स्वाहा। सौन्दर्यं सुन्दरमुखीं सन्तानाभिवर्धनीं सौभाग्यसम्पन्नां सर्वसौभाग्यवर्धनीं स्वाहा। सौन्दर्यं सुन्दरमुखीं सन्तानाभिवर्धनीं सौभाग्यसम्भाणां सर्वसौभाग्यवर्धनीं सन्तानलक्ष्मी स्वाहा। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवनिता लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविबुधकृपेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं वन्दे मुकुन्दप्रियाम्। सन्तानलक्ष्मीं जलपूर्णकुम्भकटके तथापि सुराब्धैः मुदा भगन्ति मृतदिवतीं वन्दो अदृष्टां दृष्टां महा। ॐ सन्तानलक्ष्मीं जलपूर्णकुम्भकटके स्थापितः मुदा भगन्ति मृतशक्ति वन्दो सन्तानलक्ष्मी स्वाहा। सन्तानलक्ष्मीं जलपूर्णकुम्भकटके मुक्ता भगन्ति मृतशक्ति दिवो सन्तानलक्ष्मी स्वाहा। सन्तानलक्ष्मी जलपूर्ण कुम्भकट्येता सुकरः मुदा भगन्ति त्रिपादी सन्तानलक्ष्मी स्वाहा। सन्तान महालक्ष्म्याय नमः। ओम श्री ओम श्री ओम श्री ओम स्वाहा। ओम श्री स्वाहा। ओम श्री नमः स्वाहा। ओम श्री नमः स्वाहा। ओम नमः श्री स्वाहा। महालक्ष्म्याय नमः। सकल सौभाग्यदायिनी देवी सब जगन्नाथ गोमांसं दीपावली संतान महालक्ष्मी नमः। सर्वोपचारान् समर्पयामि। ओम हिरण्यवर्णां धरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महामघ स्वाहा। तां महामघजातवेदो लक्ष्मीं मण्डकामिनीं यस्यां हिरण्यं इन्देयं कामस्वं पुरुषाणं स्वाहा। अश्वपूर्वामृतमध्यास्तिनाथप्रभूतिनीं श्रियं देवी भगवये श्रीमादेवी श्रुतां स्वाहा। तां स्वस्तितां हिरण्यप्रागारामाद्रां जगन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां विभो भगवये श्रियं स्वाहा। चन्द्रां प्रभासां शिशां जगन्तीं श्रियं लोके देवजुष्टां धारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य दां तां स्वाहा। आदित्यवर्णे तपसोति जातो वनस्पतिस्तपपृष्ठोदपिल्पः तस्य बलान् कंसानन्दु मायान्तरायाश्च भार्या लक्ष्मी स्वाहा। उपैतु मां देव सख कीर्तितपणिना सह प्रादुर्भूतो विराट् कीर्तिमृत्युं ददातु मे स्वाहा। शुद्धिवासामनां ज्येष्ठा लक्ष्मीर्नाशयाम्यहम् अभूतिफलमद्यन्त सर्वाणि तमे ग्रहाः स्वाहा। गन्धद्वारान्तरादृढानित्यपुट्टाङ्करीषिणीं ईश्वरीं सर्वभूतानां तामिवो श्रियं स्वाहा। मनसक्काममाभूतिं वाच सत्यमधीमहि वसूनां गोमनस्य पतिश्रीश्रयधामस स्वाहा। गर्धमेन प्रजा भूतानि सम्भव गर्धमां श्रियं वासय मे कुले मातरपद्मालिनीं स्वाहा। आवसृजितानि सिद्धेदवसमे गृहे निजदेवी मातरग्रश्रियं वासय मे कुले स्वाहा। आर्द्रां पुष्करणीं पुष्टिं सुवर्णां देवमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महामघ स्वाहा। आर्द्रां पुष्करणीं पुष्टिं विजयां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महामघ स्वाहा। तां महामघजातवेदो लक्ष्मीं मणपकामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वाहा। इन्देयं पुरुषाणं स्वाहा। महादेव्ये विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। श्रीवत्सस्वमायुष्यमारोग्यमावीधा शोभमानं हीयते धान्यं धनं वसुं बहुपुत्रलाभं सदसंवत्सरं दीर्घमायुः स्वाहा। सर्वोपचारान् समर्पयामि। ओम नमः इंद्राय स्वाहा, ओम अग्नये स्वाहा, ओम यमाय स्वाहा, निरुदये स्वाहा, वरुणाय स्वाहा, वायवे स्वाहा, कुबेराय स्वाहा, ईशानाय स्वाहा। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुषदेवेदं सर्वं यद्भूतं यच्च भव्यं उदावदत्तशेषाणः यतन्नेनातिरोहति एतावानस्य महिमा अधो यायाश्च पूर्णः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादैवदैपुरुषः पादोऽस्येहापवात्मनः ततो विश्वं यक्रामते शासनासने अभि तस्मात् विराटजायत विराटो अधिपुरुषः तदातोऽत्यरिक्षत पश्चात्पुमिमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञमतन्वत वसन्तो अस्यासीधाज्यं ग्रीष्म युक्तः शरद्रविः सप्तास्या सन्तरितयः कृतसप्तसमितकृताः देवादित्यज्ञन्तन्वानाम् अभद्रं पुरुषं वसुं तं यज्ञं परिप्रोक्षण्ये पुरुषं जातमग्रतः तेन देवाजयन्त साध्यार्षयच्चये तस्मात् यज्ञाः सर्वकृतः संवृतं वितराज्यं वसूविस्तारिचक्रे वायव्याने आरण्यान् ग्राम्याच्चये तस्मात् यज्ञाः सर्वकृतः त्रिजस्सामानि गिरे छन्दांसि गिरे तस्मात् यजस्तस्माज्जायन्त तस्मात् तस्माज्जायन्त एके चो भजान्तः गावो हि गिरे तस्मात् तस्माज्जाता अजामयः यत्पुरुषं जततुः कथिताव्यकल्पयन् मुखङ्गिमस्य कौ बाहु काहूरूपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहूराजन्यकृतः ऊरूदद्वैस्यः पद्भ्यां सूत्रो अजायत चन्द्रमा मनसो जातः चक्षोः अजायत गुहादिन्द्रः साग्निश्च प्राणाद्वायुरजायत नाभ्या आसि अन्तरिक्षं यो समवर्धत तद्रोगान् कल्पयन् ये दाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमदस्तु वारे सर्वाणि रूपाणि विचित्रतीरः नामानि कृत्वा वदन् यदास्ते धाता पुरस्ताज्जमुदा जगार चक्रप्रविद्वान् तदुत्तरः त्वमेवं विद्वान् अमृतैक भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयन्तु देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सन्ति यत्र पूर्वे सत्यासु देवाः अभ्यसम्भूतपृथिवीरसाश्च विश्वकर्मणः समवर्धतादि तत्यचुष्टामितद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदागमेदं पुरुषं महान्तम् आदित्यवर्णं तमतस्परस्तात् त्वमेवं विद्वान् अमृत इह भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां मदमिच्छन्ति वेततः यो देवेभ्यो आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचं ब्राह्मं जनयन्तः देवाभ्येतब्रुवन् यद्वैतं ब्राह्मणो विद्यात् च देवा सन्मसे ग्रीष्मदे लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाण अमं मनिषाण सर्वं मनिषाण सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भुवं विश्वनारायणं देवमक्षरं परमं पदं विश्वतः परमानित्यं विश्वनारायणं हरिम् समूहजीवते वदिं विश्वशाश्वतं सोमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो तत्तन्नारायणपरः नारायणपरो ध्यानं नारायणपरः यच्च किञ्च सर्वं दृश्यते श्रूयते वा अन्तर्बहिः सर्वं व्याप्य नारायणस्थितः अनन्तमव्यगुणबिन्दुं द्रवं पद्मघोषप्रतीकासं अधोजातिष्ठान्देव्याप्रतिष्ठते ज्वालमालाकुलं भाग्यस्याहितं मगत् सन्ततकं शिलां विलम्बस्यापसनिभं तस्यान्ते सुतिरकं त्वं निशिकानीयोपन्तितः नीलतो यन्मध्यन्ता विद्युल्लेखे भास्वरा नीवारसुखमद्धन्वी पीतावासधनुर्मा तस्याः मध्ये परमात्मा अवस्थितः स ब्रह्म स शिवः सह ऋषेन्द्रसूक्षरः परमस्वराट् इदं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय मे नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। विष्णोर्भृगं वीर्याणि प्रभो सम्यक् विष्णोरराणमसि पृष्ठपदि विष्णो सत्रेन्द्रो विष्णो सूरसि विष्णो ध्रुवसि वैष्णवसि विष्णवे त्वा स्वाहा। महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। श्रीवत्सस्वमायुष्यमारोग्यमाविधाचौभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः स्वाहा। ओम केशवाय स्वाहा, केशवाय नमः नारायणाय स्वाहा, नारायणाय नमः माधवाय स्वाहा, माधवाय नमः गोविंदाय स्वाहा, गोविंदाय नमः विष्णवे स्वाहा, श्रीधराय स्वाहा, श्रीधराय नमः ऋषिकेशाय स्वाहा, ऋषिकेशाय नमः पद्मनाभाय स्वाहा, पद्मोदराय नमः दामोदराय स्वाहा, दामोदराय नमः सर्वं महाविष्णवे स्वाहा। पूर्णाहुतिकालः। நட்சத்திர நட்சத்திர வச்சு பண்ணுவோம் இல்லையா? இது நட்சத்திரம் கணபதியில் மட்டும்தான். சுசிலுக்கு குழந்தை வருது இல்லையா? லேட்டாக தான் ஜாயின் பண்ணாரு. மெசேஜ் என்ன என்ன லேட்டாக தான் ஜாயின் பண்ணாரு. அவங்க நட்சத்திரம் அவங்க ஸ்பான்சர்ஸ் மட்டும் ஒரு முக்கியமான விஷயம் நட்சத்திரம் ஆவாகனம் பண்ணிட்டேன் எல்லாத்தையும். வேறு ஏதாவது? Sushil Katka. Sushil Katka is our one of the sponsors, is going to beget a child. So we are going to use his Rohini नक्षत्रे वृषभरासौ सुशील कटका नामधेयस्य यजमानस्य सत्सन्तान wife பேரு ரீதாவா? ரீதா தானே? ரீதா தான் போட்டுருக்காரு. उत्तराषाढान्द्रे मकररासौ जातायाः रीता नाम्न्याः दम्पत्योः सुन्दरसुगुणपुत्रावाप्त्यर्थं सर्वाभीष्टसिद्ध्यर्थं सन्तानलक्ष्मी परिपूर्ण अनुग्रहदासिद्ध्यर्थं सन्तानलक्ष्मी पूजान्ते अस्य दम्पत्योः सर्वविघ्ननिवारणार्थं सन्तानमहालक्ष्मी मनसा सङ्कल्पितप्रकारेण सन्तानलक्ष्मीम् अनुग्रह प्रसाद स्वाहा स्वाहा। We wish him to beget a very good child. Santana Lakshmi's Purna blessings will be there for you, Mr. Sushil Katka. சுகப்பிரசவமாக தாயும் செய்யும் நலமாக பண்றதுக்காக The delivery will be very easy, and we pray for your wife and a very good child. Now we are going to do the Purnahuti ritual. எப்போ டேட் சார் ஆகுது? எப்போ வேணா அப்படிங்க. திருவாதிரை புனர்பூசம் பூசம் We thank Ashtalakshmi sponsors Hero Bachchan and family, Surapanjo Sai Praveen and family, Manju Mangal Naintara and family, Sushil Katka and family, Bhargav Atmuri and family, Henna Latta and family, Prem Adis and family. We already done Sankalpa at the beginning for all the family members. அதோட இல்லாம கலசத்திலையும் எல்லா நட்சத்திரமும். We also done the nakshatra avaranam for all the sponsors. பார்த்தா தெரியும் இல்ல எல்லா நட்சத்திரமும் ஆவாரணம் பண்ணிருக்கோம். If you have missed it, please watch the recordings after we upload it. Now it is Purnahuti. So please take the blessings. Please pray for 2 minutes. All the prayers we will take it and we will submit to the lotus feet of Santana Lakshmi, who is already gracing her presence. Please pray for 2 minutes. ஒவ்வொரு ஹோமத்திலையும் நம்ம வந்து கலசத்துல இந்த ஸ்பான்சர் பண்ணாவுடைய நட்சத்திரத்தை ஆவாகனம் பண்றோம். So in all the homes we are doing avaganam with use in the kalasa by using the nakshatra of the sponsors. So that is the process. We will first do sankalpa using the name and nakshatra, and then we will do the kalasa avaganam using the sponsors nakshatra, and then only all the rituals will start. Ganapathi ஹோமத்துல நட்சத்திரத்தை ஹோமம் பண்றோம். அந்த 54 கணபதி in 54 Ganapati series we are using all the name and nakshatra, and we are doing the homam in Agni. So that is the process which we are following. Now please take the blessings, and after taking the prayers, after submitting your prayers, please stand up. We are going to do the Purnahuti. Namaskar. We are going to offer our prayers and these auspicious materials to the Mahalakshmi, who is in the form of Santana Lakshmi today, to grant you the greatest boon in life. Om Gananam Dva Ganapatim Havamahe Kavinkaveenam Umasravatamam Jayattarayam Brahmanam Brahmanaspadaara Shrinvan Nodivisi Dasadanam Purnahuti Uttamam Juhoti Sarvam Vai Purnahuti Sarvameva Apnoti Adojam Vai Purnahuti Asyameva Pratishthati. Om Sri Hrim.